क्षान्तिश्चेत् कवचेन किं किमरिभिः क्रोधोऽस्ति चेद्देहिनां ज्ञातिश्चेदनलेन किं यदि सुहृद्दिव्यौषधैः किं फलम् किं सर्पैर्यदि दुर्जनाः किमुधनैर्विद्या न वद्या यदि व्रीडा चेत् किमु भूषणैः सुकविता यद्यस्ति राज्येन किम्। नमः सर्वेभ्यः संस्कृतानुरागी जनेभ्यः। अद्य पुनः विद्यायाः महत्त्वं वर्णयत् पद्यमेकं वयं पश्यामः। अत्र किमपि अमूल्यम् अस्माकं समीपे अस्ति चेत् अन्यस्य कस्यचित् वस्तुनः आवश्यकता न भवति इति वदन् विद्यायाः महत्त्वं कविः वर्णितवान् अस्ति। एतस्य पद्यस्य पदच्छेदम् आदौ पश्यामः। क्षान्तिः चेत् कवचेन किम् अरिभिः क्रोधः अस्ति चेत् देहिनां ज्ञातिः चेत् अनलेन किं यदि सुहृत् दिव्यौषधैः किं फलम् किं सर्पैः यदि दुर्जनाः किमु धनैः विद्या अनवद्या यदि व्रीडा चेत् किमु भूषणैः सुकविता यदि अस्ति राज्येन किम्। अत्र अस्ति इति क्रियापदं द्विवारं प्रयुक्तं। वस्तुतः तत् क्रियापदं सर्वत्र अन्वेति। तथैव फलम् इति पदम् एकवारं प्रयुक्तं। सर्वत्र लघुवाक्येषु तस्यापि अन्वयः अत्र अस्ति। आरम्भे एकं वाक्यं तथा कृत्वा पश्यामः, अनन्तरं यथा अस्ति तथैव अर्थबोधं प्राप्नुमः। क्षान्तिः चेत् कवचेन किम् इति प्रश्नं कृतवान्। अत्र क्षान्तिः अस्ति चेत् कवचेन किं फलम् इत्यर्थः अस्ति। तर्हि क्षान्तिः नाम किं? क्षान्तिस्तितिक्षाभिध्यातु इति कोशे उक्तमस्ति। क्षम् इति धातुः क्तिन् इति प्रत्ययः अस्ति तत्र। सहिष्णुता सहनशीलता इत्यर्थः। शमोदमस्तपश्चैव क्षान्तिरार्जवमेव च इति भगवद्गीतायामपि श्रीकृष्णः क्षान्तिः इति गुणस्य उल्लेखं करोति। ब्राह्मणस्य लक्षणम् इति तत्र सः वदति। सहनशीलता सहिष्णुता अस्ति चेत् कवचेन किम् इति पृच्छति। कवचं नाम किम्? उरच्छदः कङ्कटको जागरः कवचोस्त्रियाम् इति वदति। देहस्य रक्षणार्थं युद्धादिकार्ये कवचं धार्यते। तत्र शरेभ्यः देहस्य उरसः रक्षणं भवति। अतः तादृशम् एकं रक्षाकवचम् आवश्यकं भवति वा यदि क्षान्तिः अस्ति चेत्? न। यदि सहिष्णुता अस्ति तदे सा एव अस्माकं कवचं भवति, अस्मान् रक्षति। पुनः कवचस्य आवश्यकता नास्ति। तन्नाम यदि
अस्मासु सहिष्णुताभावः अस्ति, अस्माकं कोऽपि वैरी न भवति, तेन अस्माकम् उपरि आक्रमणमपि न भवति, अतः कवचस्य आवश्यकता एव न भवति। अग्रे वदति देहिनां क्रोधः अस्ति चेत् अरिभिः किम्? अरिः नाम वैरी, रिपौ वैरि सपत्नारि द्विषद्वेषण दुर्हृदः। वैरिणः किं कुर्वन्ति? अस्माकम् उपरि आक्रमणं कुर्वन्ति, तेन अस्माकं प्राणहानिः भवेत्। परन्तु क्रोधः अस्ति चेत्, क्रोधः कोपक्रोधामर्षरोष प्रतिघारुत्क्रुधौ स्त्रियौ इति कोशे उक्तमस्ति। तन्नाम यदि क्रोधः अस्ति चेत् वैरिणाम् आवश्यकता न भवति किं कर्तुं? नाशं कर्तुं। भगवद्गीतायामपि श्रीकृष्णः उक्तवान् अस्ति, क्रोधाद् भवति सम्मोहः, सम्मोहात् स्मृतिविभ्रमः, स्मृतिभ्रंशात् बुद्धिनाशो, बुद्धिनाशात् प्रणश्यति। यदि क्रोधः भवति तेन सम्मोहः, सम्मोहात् स्मृतिविभ्रमः भवति, स्मृतिभ्रंशः भवति चेत् बुद्धिनाशः भवति, बुद्धिनाशः भवति चेत् मानवः प्रणश्यति, नाशमेव प्राप्नोति। अतः क्रोधः अस्ति चेत् अन्यैः अरिभिः भवितव्यमिति नास्ति नाशं प्राप्तुं। कामः, क्रोधः, लोभः, मोहः, मदः, मात्सर्यम् इति षड्वैरिणः अस्माकम् अन्तः सन्ति। अतः क्रोधः एकः अपि पर्याप्तः अस्माकं नाशनार्थम्। अतः अन्यवैरिभिः तत्र भवितव्यमिति नास्ति। ज्ञातिश्चेत् अनलेन किं? ज्ञातिः, ज्ञातिः नाम सगोत्र बान्धवज्ञाति बन्धु स्वस्वजनाः समाः। गोत्रजः, सगोत्रः, बान्धवः, बन्धुः, दायादः इत्यपि अस्ति तस्य। यः दायस्य अधिकारी भवति, सम्पत्तेः अधिकारी भवति। यदि कस्यचित् पुरुषस्य पुत्रद्वयम् अस्ति, बाल्यकाले सोदरौ, परन्तु अनन्तरं दायादौ भवतः। अतः तेन द्वयोः मध्ये द्वेषस्य आविर्भावः भवेत्। तथा भवति चेत् किं भवति? यदि द्वेषः भवति द्वयोः मध्ये, तर्हि अनलः, अनलः नाम अग्निः, तस्य आवश्यकता न भवति। आश्रयाशो बृहद्भानुः कृशानुः पावकोनलः। अग्नेः आवश्यकता एव न भवति। अग्निः किं करोति? दहनं करोति सर्वान्। तथैव ज्ञातिः अस्ति चेत् सः सम्पूर्णपरिवारं दहति। तस्य द्वेषः अस्मान् सर्वान् दहति इत्यर्थः। अतः अग्निना प्रयोजनं नास्ति, नाम अग्नेः आवश्यकता न भवति इति कविः वदति। यदि सुहृत् दिव्यौषधैः किं फलम्? सुहृत् नाम मित्रं, वयस्यः, वयस्य स्निग्धः सवया अथ मित्रं सखा सुहृत्। यदि मित्रम् अस्ति
दिव्यौषधैः, दिव्यम औषधम दिव्यौषधम, दिव्यानि औषधानि दिव्यौषधानि तैः किं फलं, किमपि प्रयोजनं नास्ति। नाम यदि सुहृत् अस्ति, सुहृत् इत्युक्ते यस्य हृदयं शोभनम् अस्ति, सः शोभनहृदययुक्तः, यदि तादृशः वयस्यः अस्ति तर्हि रोगः एव नायाति। अस्माकं मनः सर्वदा आह्लादितं भवति मित्रेण, तेन कारणेन रोगः न आयाति, अतः औषधस्यापि प्रयोजनं नास्ति, आवश्यकता नास्ति। अतः औषधैः किं फलम् इति कविः पृच्छति। किं सर्पैर्यदि दुर्जनाः, दुर्जनाः सन्ति चेत् सर्पाणामपि आवश्यकता न भवति। नाम अत्र आवश्यकता न भवति इत्युक्ते सर्पैः यत् दुष्टं कार्यं क्रियते तादृशं कार्यं दुर्जनाः एव कुर्वन्ति इत्यर्थः। सर्पः प्रदाकुर्भुजगो भुजङ्गोहिर्भुजङ्गमः, सर्पाणां दन्ते विषं भवति, परन्तु दुर्जनानां सम्पूर्णकाये विषं भवति, विषमयं कायं तेषां। सर्वाङ्गे दुर्जनस्य तत् इति सुभाषितकारेण उक्तमस्ति। अतः यदि दुर्जनाः सन्ति, दुष्टाः जनाः, पिशुनो दुर्जनः खलः, यदि दुर्जनाः सन्ति तर्हि सर्पाणां तत्र अस्तित्वं नावश्यकं, किं कर्तुं, नाशं कर्तुं, मरणं दातुम् इत्यर्थः। यदि अनवद्या विद्या अस्ति धनैः किम्, अनवद्या अनिन्दिता, अवद्यं नाम कुत्सितं निन्दितम् इत्यर्थः। कुपूय कुत्सितावद्य इत्यादि शब्दैः तस्य वर्णनं कोशे अस्ति। अतः अनवद्या विद्या, अनिन्दिता अकुत्सिता विद्या अस्ति चेत् धनैः प्रयोजनं नास्ति, धनानाम् अथवा धनस्य आवश्यकता एव नास्ति। रिक्तं रक्तं धनं वसु, सम्पत्तिः इत्यर्थः। सम्पत्तेः आवश्यकता एव न भवति। विद्या अस्ति चेत् सा विद्याया विमुक्तये, सर्वबन्धनेभ्यः अस्मान् मोचयति या, सा एव विद्या भवति। सा अस्ति चेत् पुनः धनस्य आवश्यकता न भवति। व्रीडा चेत् किमु भूषणैः, व्रीडा नाम लज्जा, मन्दाक्षं ह्रीस्त्रपा व्रीडा लज्जा सापत्रपान्यतः इति कोशकारः उक्तवान्। ह्रीः व्रीडा लज्जा, मुखे काचित् लज्जा भवेत्, लज्जाभावः भवेत् कश्चित्, तेन सौन्दर्यं वर्धते। अत्र लज्जाभावः नाम कुकार्यं कर्तुं लज्जा इत्यपि वयं स्वीकर्तुं शक्नुमः। नाम कुकार्यं कर्तुं मनः न भवति इत्यपि। पुनः यदि लज्जा नाम दाक्षिण्यं वा अथवा विनयशीलता, तथापि वयं स्वीकर्तुं शक्नुमः। तेषामेव लज्जा भवति किञ्चित्। लज्जा नाम दुष्टं कार्यं कृत्वा
या अनुभूयते सा लज्जा न अत्र व्रीडा इत्युक्ते सहजा लज्जा। विशेषतः नारीणां भूषणम् इति वदन्ति। यदि मुखे लज्जाभावः अस्ति तर्हि भूषणैः किं प्रयोजनम्? भूषणानाम् आवश्यकता एव न भवति। भूषणं नाम आभूषणम्, आभरणम्, अलङ्कारः, तस्य आवश्यकता एव न भवति। लज्जा एव सौन्दर्यं ददाति। सुकविता यद्यस्ति राज्येन किं? सुकविता, कवयति वर्णयति इति कविः। शोभनः कविः सुकविः, तस्य भावः सुकविता। कविः इत्युक्ते पण्डितः इत्यपि अर्थः अस्ति इति वयं पूर्वतनेषु पद्येषु दृष्टवन्तः स्मः। अत्रापि यदि पाण्डित्यम् अस्ति, कवित्वम् अस्ति, तर्हि राज्येन किं? राज्यम् अपि नावश्यकम्, तस्य इतोपि महत्त्वम् अस्ति। यतः स्वदेशे पूज्यते राजा, विद्वान् सर्वत्र पूज्यते। यदि वयं राजानः भवामः तर्हि केवलम् अस्माकं प्रजाः अस्मान् पूजयन्ति। यदि वयं पण्डिताः भवामः सर्वत्र सर्वासु दिक्षु अस्माकं कीर्तिः प्रसरति, तथैव गौरवम् अपि दीयते सर्वत्र। अतः यदि पाण्डित्यम् अस्ति, यदि कवित्वम् अस्ति, राज्येन किमपि प्रयोजनं नास्ति इति कविः अत्र बहु सुन्दरतया वर्णितवान् अस्ति। अन्ततो गत्वा तस्य उद्देश्यम् अस्ति विद्यायाः पाण्डित्यस्य च वर्णनम्। अनुषङ्गेण तत्र तत्र अन्यभावान् अपि अन्यविचारान् अपि अत्र आनीतवान् अस्ति। क्षान्तेः तथा सुहृदः विद्यायाः महत्त्वं वर्णयन् क्रोधस्य, दुर्जनस्य, ज्ञातेः अपायः, तेन यत् कष्टं भवति तदपि अत्र वर्णितवान् अस्ति। अतः सङ्ग्राह्यं पद्यम् अस्ति, अस्माभिः सर्वदा मनसि स्थापनीयं पद्यम् अस्ति। शार्दूलविक्रीडितवृत्ते निबद्धमस्ति। एतस्य अन्वयमेकवारं पश्यामः। क्षान्तिः चेत् कवचेन किं? देहिनां क्रोधः अस्ति चेत् अरिभिः किं? ज्ञातिः चेत् अनलेन किं? यदि सुहृत् दिव्यौषधैः किं फलम्? यदि दुर्जनाः सर्पैः किं? यदि अनवद्या विद्या धनैः किं? व्रीडा चेत् भूषणैः किं? यदि सुकविता अस्ति राज्येन किम्? एतत् पद्यं विद्वान् डॉक्टर कृ गणपतिभट्टमहोदयः आदौ गीतवान् अस्ति। अनुसन्धानं महाबलभट्टः गोवा। धन्यवादः।